श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीन मुखमश्रवस्तवं ज्येष्ठराजं ब्रह्मणस्पतः शृण्वन्नोतिभिः सेदसाधनम् गणो देवी सरस्वती वाचभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। नमो भगवते रुद्राय। ओं नमस्ते रुद्रमन्यभूतो देशभे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यात इषु शिवतमा शिवं बभूव ते धनुः शिवाशरव्यायात वदयानो रुद्रमणय। याते रुद्रशिवातनूरघोरा पापकाशिनी यानस्तनुभासन्तमया गिरिशन्धाभिजागतीः यामिषं गिरिशन्तहस्तविभर्षस्तव शिवाङ्गिरिधृतां कुरुमाहिगुं पुरुषं जगते शिवेण वचसा त्वा गिरिजाक्षावदावती यथा नः सर्वविद्जगदयक्ष्मगं सुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्योऽभिषके अहीनस्तसर्वाञ्जम्भयन् सर्वाश्चयादु धान्यः अरुव्यस्तामरुणमुदमप्लुस्तु मङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षुश्रुता सहस्रसो वैशागुम्भेण हीमहे अरव्यो मदर्पधनेरग्रीवो विरोहितः वैनं गोपादृशन्नदृशन्नदहार्यः वैनं विश्वाभूतानि दृष्टो मणयाधिरः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वेणुसे भगो ये अस्य सत्त्वानोऽन्देभ्यो करन्नमः रमञ्जुरन्मनस्वभयोराग्नियोर्गाम् यासदेहस्तैरवः परासापगमो मम अवधत्य सुरस्वकं सहस्राक्षसदे हे कल्याणाहासिमोनस्वमनाभव विद्यन्नर्गवर्धिरो विशल्यो बाणमागुम्भुता हरे सन्नस्तेषमहापुरस्य निसङ्गतिः याते हे धर्मे दुष्टमहस्ते बभूवदे धनुः यास्मान् विश्वतस्मयक्ष्मया वरिभुजा नमस्ते अस्वायुधायानादताय दृष्टवे प्रभाभ्यामदते नमो बाहुभ्यां तपदन्वने हरिते तन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो ये दुष्टभारे अस्मन्निदेहितम् अम्बवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हर हर सोमाय रुद्राय नमस्ताम्बाय दारुणाय नमः शङ्गाय नमः शुभदये नमः उग्राय भीमाय नमो अग्रे समदाय दूरे पदाय नमो हन्त्रे दहनीयते नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे तमयो भवेत नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय नमः तीर्थ्याय मूल्याय नमः भार्याय भार्याय नमः प्रहरणाय जोत्करणाय नमः धार्याय दालाभ्याय नमः शक्याय नमः नमः श्रीकथ्याय प्रवाक्याय त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकवन्दनान् मृत्योर्मुखीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकवन्दनान् मृत्योर्मुखीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
नृत्योर्मुक्षीयमां प्रभाते संच मे मयश्च मे प्रियं च मे नुकामश्च मे सोमरसश्च मे भद्रं च मे श्रेयश्च मे मत्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे दत्ता च मे श्रेमश्च मे सदृश्च मे विष्णुं च मे महत्व संविच्च मे यात्रिं च मे सूर्च मे प्रदोश्च मे श्रेयं च मे नैस्मृतं च मे अमृतं च मे यक्ष्मं च मे नामैश्च मे जीवादुश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे सुखं च मे शिखरं च मे दोषा च मे सुधनं च मे ॐ मेधा देवी जुषमाणानाय विश्वासी भद्रासुमनस्यमाना अयाजुष्टानुसमाना सुरुक्तान् बृहत्वदेव विदते सुवीराः याजुष्टऋषद्भवति देवत्वया ब्रह्मर्षेरत्वया याजुष्टस्कृतं विन्दते वसानो ऋषद्भद्रविणो नमेते मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना उवावागत्रामुष्टरस्वया अवसराजुया मेधागं सर्वेषु जन्मनः दैवीः मेधा सरस्वती सा मां मेधा सरस्वती आमां मेधा सरस्वतीर्ण्यवर्णागतीजगम्याम् ऊर्जस्वती मयसा विन्वमाना सा मां मेधा सुप्रतीकाजुषन्ताम् मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि प्रजां मयि सूर्यो भ्राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानयो परेण नागं निहितं गुहायां विभ्राजते तथ्यतया विशन्ते वेदान्तविज्ञाननित्यथार्था संन्यासयोगाध्यतयश्रुतत्वाः ये ब्रह्मलोके सुपरान्तकाले परामृतात् परिमुच्यन्ति सर्वे अघरं विभावं परमेश्वरोधं यत्पुण्डरीकं परमत्यसघ्रस्थम् तत्नाविदह्नं गगनं विशोधस्तस्मिन् गदन्तस्तदुपासितव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः अस्य प्रकृतिलीनस्य परस्य महेश्वरः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधि नमस्कृतामित्रिषावहै ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं क्षम्यतां देवनारायणि नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समस्वता ईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा समस्वता ईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षसा ईश्वरः हरिः ओं दत्तश्री ईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ओम् गजानना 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 प्रथम पूजन गणराया प्रथम पूजन गणराया गजानना गजानना प्रार्थना श्री गणराया प्रार्थना
प्रथम पूजन गणराया गजानना गजानना प्रथम प्रार्थना श्री गणराया बोधरा गणराया गजानना गजानना ओ बाबा साई
ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమః శివాయ. ఓం నమో నారాయణాయ. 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 ఓం నమో భగవతే వాసుదేవాయ. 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 ఓం నమః శివాయ. ఓం నమో నారాయణాయ. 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 ఓం నమో భగవతే వాసుదేవాయ. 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 గోవింద హరి గోపాల హరి రాధారమణ హరి గోవింద. హరి గోవింద హరి గోపాల హరి రాధారమణ హరి గోవింద. గోవింద హరి గోపాల హరి రాధారమణ హరి గోవింద. హరి గోవింద హరి గోపాల హరి రాధారమణ హరి గోవింద. గోవింద హరి గోపాల హరి రాధారమణ హరి रमण हरि गोविंद। साईनाथ भगवान, साईनाथ भगवान, साईनाथ भगवान, साईनाथ भगवान, साईनाथ भगवान,
महाराज ओ गुरु महाराज समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति